युगे श्री स्वामे समरदावता रदारकि मा ब्रह्मानन्दा परमसुखदा एवं ज्ञानमूर्षी द्वान्द्वातीता भगनसदृशा त्वमशा एकां नित्यां विमलमचर सरबीआिभूता भावासीतां त्रिगुणरहिता सद्गुरू तां नमामि गुरोरा ब्रह्मा गुरोरविष्णो गुरोरदेवो ईश्वर गुरु सक्षात परब्रह्म तस्मै श्री गुरुवे नमः हरे सद्गुरु स्वामी समर्थ महाराज देवताभ्यो नमः आवाहनते तुषि पत्रं समरापयमे गुरु स्वामी समर्थमाराधे वता व्यो नमः कृतस्नानं समर्पयामि कृतस्नानान्तरेण शुद्धोदकस्नानम् समर्पयामि सकलपूजा ते सर्व उपचारात्

एवं दादनतम सा योगे योगनावरा नमः व्रातपदे नमः गणपदे नमः ब्रह्मत्वदे नमस्य चूलंबोदर एकदंताय विघ्नाशिने शिवसुदाय श्री वरदमूर्तये नमो नमः करुणावतारं संसारसारम् बुद्धिकेन्द्रारम् सदा वसन्ते हृदयारविन्दे भवं भवामि जयत्रं नमामि श्री सद्गुरु स्वामी समर्थमारा देवता व्यो नमः कर्पूरनिराजरम् सङ्गर्षयामि पुरा ब्रह्माय विद्महे परमांसाय धीमहि कण्डां स्वामी प्रचोदयात् श्रीसद्गुरु स्वामी समर्चमारा देवताभ्यो नमः मन्त्रपुष्पाञ्जलि समर्पयामि श्री सद्गुरु स्वामी समर्थमारा देवताभ्यो नमः प्रार्थना पूर्वाक् नमस्कारं करोमि हरि ओं तत्स हरि ओं तत्स हरि ओं तत्स श्री स्वामी समरत जय जय स्वामी समरत श्री स्वामी समरत जय जय स्वामी समरत मारा श्री स्वामी समरत जय जय स्वामी समरत स्वामी समरत जय जय स्वामी समरत